चाञ्चल्यारुणलोचनाञ्चितकृपा चन्द्रार्कचूडामणिं चारुस्मेरमुखां चराचरजगत् संरक्षणीं तत्पदाम् चञ्चम्पकनासिकाग्रविलसन् मुक्तामणिरञ्जितां श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। कस्तूरीतिलकाञ्चितेन्दुविलसत् प्रोद्भासि फालस्थली कर्पूरद्रवमिश्रचूर्णखदिराम् आमोदोलसद्वीटिकाम् लोलापाङ्गतरङ्गितैरधिकृपा सारैर्नतानन्दिनीं श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। राजन्मत्तमराळमन्दगमनां राजीवपत्रेक्षणां राजीवप्रभवादिदेवमकुटे राजत्पदाम्भोरुहां राजीवायतमन्दमण्डितकुचां राजाधिराजेश्वरी श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। षट्ताराङ्गणदीपिकां शिवसतीं षड्वैरिवर्गापहां षट्चक्रान्तरसंस्थितां वरसुधां षड्योगिनीवेष्टिताम् षट्चक्राञ्चितपादुकाञ्चितपदां षड्भावगां षोडशीं श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। श्रीनाथादृतपालितत्रिभुवना श्रीचक्रसञ्चारिणीं ज्ञानासक्तमनोजयौवनलस गन्धर्वकन्याधृतां दीनानामातिवेलभाग्यजननीं दिव्याम्बरालङ्कृतां श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। लावण्याधिकभूषिताङ्गलतिकां लाक्षालसद्रागिणीं सेवायातसमस्तदेववनितां सीमन्तभूषान्वितां भावोल्लासवशीकृतप्रियतमां भण्डासुरच्छेदिनीं श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। धन्यां सोमविभावनीयचरितां धाराधरश्यामलां मुन्याराधनमेदिनीं सुमवतां मुक्तिप्रदानव्रतां कन्यापूजनसुप्रसन्नहृदयां काञ्चीलसन्मध्यमां श्रीशैलस्थलवासिनीं
श्रीनाथवासिनीं भगवतीं श्रीमातरं भावये। कर्पूरागरुकुङ्कुमाङ्कितकुचां कर्पूरवर्णस्थितां कृष्टोत्कृष्टसुकृष्टकर्मदहनां कामेश्वरीं कामिनीं कामाक्षीं करुणारसार्द्रहृदयां कल्पान्तरस्थायिनीं श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। गायत्रीं गरुडध्वजां गगनगां गान्धर्वगानप्रियां गम्भीराङ्गजगामिनीं गिरिसुतां गन्धाक्षतालङ्कृतां गङ्गागौतमगर्गसन्नुतपदां गां गौतमीं गोमतीं श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। चाञ्चल्यारुणलोचनाञ्चितकृपा चन्द्रार्कचूडामणिं चारुस्मेरमुखां चराचरजगत् संरक्षणीं तत्पदां चञ्चम्पकनासिकाग्रविलसन् मुक्तामणिरञ्जितां श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। कस्तूरीतिलकाञ्चितेन्दुविलसत् प्रोद्भासि फालस्थली कर्पूरद्रवमिश्रचूर्णखदिराम् आमोदोलसद्वीटिकां लोलापाङ्गतरङ्गितैरधिकृपा सारैर्नतानन्दिनीं श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। राजन्मत्तमराळमन्दगमनां राजीवपत्रेक्षणां राजीवप्रभवादिदेवमकुटे राजत्पदाम्भोरुहां राजीवायतमन्दमण्डितकुचां राजाधिराजेश्वरी श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। षट्ताराङ्गणदीपिकां शिवसतीं षड्वैरिवर्गापहां षट्चक्रान्तरसंस्थितां वरसुधां षड्योगिनीवेष्टितां षट्चक्राञ्चितपादुकाञ्चितपदां षड्भावगां षोडशीं श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। श्रीनाथादृतपालितत्रिभुवनां
श्रीचक्रसञ्चारिणी ज्ञानासक्तमनोजयौवनलस गन्धर्वकन्याधृतां दीनानामातिवेलभाग्यजननीं दिव्याम्बरालङ्कृतां श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। लावण्याधिकभूषिताङ्गलतिकां लाक्षालसद्रागिणीं सेवायातसमस्तदेववनितां सीमन्तभूषान्वितां भावोल्लासवशीकृतप्रियतमां भण्डासुरच्छेदिनीं श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। धन्यां सोमविभावनीयचरितां धाराधरश्यामलां मुन्याराधनमेदिनीं सुमवतां मुक्तिप्रदानव्रतां कन्यापूजनसुप्रसन्नहृदयां काञ्चीलसन्मध्यमां श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। कर्पूरागरुकुङ्कुमाङ्कितकुचां कर्पूरवर्णस्थितां कृष्टोत्कृष्टसुकृष्टकर्मदहनां कामेश्वरीं कामिनीं कामाक्षीं करुणारसार्द्रहृदयां कल्पान्तरस्थायिनीं श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। गायत्रीं गरुडध्वजां गगनगां गान्धर्वगानप्रियां गम्भीराङ्गजगामिनीं गिरिसुतां गन्धाक्षतालङ्कृतां गङ्गागौतमगर्गसन्नुतपदां गां गौतमीं गोमतीं श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। चाञ्चल्यारुणलोचनाञ्चितकृपा चन्द्रार्कचूडामणिं चारुस्मेरमुखां चराचरजगत् संरक्षणीं तत्पदां चञ्चम्पकनासिकाग्रविलसन् मुक्तामणिरञ्जितां श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। कस्तूरीतिलकाञ्चितेन्दुविलसत् प्रोद्भासि फालस्थली कर्पूरद्रवमिश्रचूर्णखदिराम् आमोदोलसद्वीटिकाम् लोलापाङ्गतरङ्गितैर
श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। राजन्मत्तमराळमन्दगमनां राजीवपत्रेक्षणां राजीवप्रभवादिदेवमकुटे राजत्पदाम्भोरुहां राजीवायतमन्दमण्डितकुचां राजाधिराजेश्वरी श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। षट्ताराङ्गणदीपिकां शिवसतीं षड्वैरिवर्गापहां षट्चक्रान्तरसंस्थितां वरसुधां षड्योगिनीवेष्टिताम् षट्चक्राञ्चितपादुकाञ्चितपदां षड्भावगां षोडशीं श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। श्रीनाथादृतपालितत्रिभुवना श्रीचक्रसञ्चारिणीं ज्ञानासक्तमनोजयौवनलस गन्धर्वकन्याधृतां दीनानामातिवेलभाग्यजननीं दिव्याम्बरालङ्कृतां श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। लावण्याधिकभूषिताङ्गलतिकां लाक्षालसद्रागिणीं सेवायातसमस्तदेववनितां सीमन्तभूषान्वितां भावोल्लासवशीकृतप्रियतमां भण्डासुरच्छेदिनीं श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। धन्यां सोमविभावनीयचरितां धाराधरश्यामलां मुन्याराधनमेदिनीं सुमवतां मुक्तिप्रदानव्रतां कन्यापूजनसुप्रसन्नहृदयां काञ्चीलसन्मध्यमां श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। कर्पूरागरुकुङ्कुमाङ्कितकुचां कर्पूरवर्णस्थितां कृष्टोत्कृष्टसुकृष्टकर्मदहनां कामेश्वरीं कामिनीं कामाक्षीं करुणारसार्द्रहृदयां कल्पान्तरस्थायिनीं श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। गायत्रीं गरुडध्वजां गगनगां गान्धर्वगानप्रियां गम्भीराङ्गजगामिनीं गिरिसुतां गन्धाक्षतालङ्कृतां
गङ्गा गौतमगर्गसन्नुतपदां गां गौतमीं गोमतीं श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। इति श्री भ्रमराम्बाष्टकं सम्पूर्णम्।